श्रीललितासहस्रनामस्तोत्रम्। अगस्त्य उवाच। अश्वानन महाबुद्धे सर्वशास्त्रविशारदा कथितं ललिता देव्याश्चरितं परमाद्भुतम्। पूर्वं प्रादुर्भवो मातुः ततः पट्टाभिषेचनम् भण्डासुरवधश्चैव विस्तरेण त्वयोदितः। वर्णितं श्रीपुरञ्चापि महाविभवविस्तरम् श्रीमत्पञ्चदशाक्षर्या महिमा वर्णितस्तथा। षोडन्यासादयो न्यासान्यासखण्डे समीरिताः अन्तर्यागक्रमश्चैव बहिर्यागक्रमस्तथा महायागक्रमश्चापि पूजाखण्डे प्रकीर्तिताः। पुरश्चरणखण्डे तु जपलक्षणमीरितम् होमखण्डे त्वया प्रोक्ते होमद्रव्यविधिक्रमः। चक्रराजस्य विद्याया श्रीदेव्या देशिकात्मनोः रहस्यखण्डे तादात्म्यं परस्परमुदीरितम्। स्तोत्रखण्डे बहुविधा स्तुतयः परिकीर्तिताः मन्त्रिणी दण्डिनी देव्याः प्रोक्ते नाम सहस्रके। न तु श्रीललिता देव्याः प्रोक्तं नाम सहस्रकम्। तत्र मे संशयो जातो हयग्रीवदयानिधे किं वा त्वया विस्मृतं तज्ज्ञात्वा वा समुपेक्षितम्। मम वा योग्यता नास्ति श्रोतुं नाम सहस्रकम्। किमर्थं भवता नोक्तं तत्र मे कारणं वद। सूत उवाच। इति पृष्टो हयग्रीवो मुनिना कुम्भजन्मना प्रकृष्टो वचनं प्राह तापसं कुम्भसम्भवम्। श्रीहयग्रीव उवाच। लोपामुद्रापदे अगस्त्य सावधानमनः शृणु नाम्नां सहस्रं यन्नोक्तं कारणं तद्वदामि ते। रहस्यमिति मत्वाहं नोक्तवांस्तेन चान्यथा पुनश्च पृच्छते भक्त्या तस्मात् तत्ते वदाम्यहम्। ब्रूयात् शिष्याय भक्ताय रहस्यमपि देशिकः भवता न प्रधेयं स्यादभक्ताय कदाचन। न शठाय न दुष्टाय नाविश्वासाय कर्हिचित् श्रीमातृभक्तियुक्ताय श्रीविद्याराजवेदिने उपासकाय शुद्धाय देयं नाम सहस्रकम्। यानि नाम सहस्राणि सद्यः सिद्धिप्रदानि वै तन्त्रेषु ललिता देव्यास्तेषु मुख्यमिदं मुने। श्रीविद्यैव तु मन्त्राणां तत्र कादिर्यथा परा पुराणां श्रीपुरमिव शक्तीनां ललिता यथा श्रीविद्योपासकानां च यथा देवो वरः शिवः तथा नाम सहस्रेषु वरमेतत्प्रकीर्तितम्। यथास्य पठनाद्देवी प्रीयते ललिताम्बिका अन्यनाम सहस्रस्य पाठान्न प्रीयते तथा। श्रीमातुः प्रीतये तस्मादनिशं कीर्तयेदिदम्। बिल्वपत्रैश्चक्रराजे योर्चयेन् ललिताम्बिकाम् पद्मैर्वा तुलसीपुष्पैरेभिर्नाम सहस्रकैः सद्यः प्रसादं कुरुते तस्य सिंहासनेश्वरी। चक्राधिराजमभ्यर्च्य जप्त्वा पञ्चदशाक्षरीम् जपान्ते कीर्तये नित्यम् इदं नाम सहस्रकम्। जपपूजाद्यशक्तश्चेत् पठेन्नाम सहस्रकम्। साङ्गार्चने साङ्गजपे यत्फलं तदवाप्नुयात् उपासने स्तुतिरन्याः पठेदभ्युदयो हि सः। इदं नाम सहस्रं तु कीर्तयेन्नित्यकर्मवत्। चक्रराजार्चनं देव्या जपो नाम्नां च कीर्तनम्। भक्तस्य कृत्यमेतावदन्यदभ्युदयं विदुः। भक्तस्यावश्यकमिदं नाम साहस्रकीर्तनम्। तत्र हेतुं प्रवक्ष्यामि शृणु त्वं कुम्भसम्भवा। पुरा श्रीललिता देवी भक्तानां हितकाम्यया। वाग्देवीर्वशिनी मुख्या समाहूयेदमब्रवीत्। वाग्देवतावशिन्याद्या शृणुध्वं वचनं मम। भवत्यो मत्प्रसादेन प्रोल्लसद्वाग्विभूतयः। मद्भक्तानां वाग्विभूतिप्रदाने विनियोजिताः। मच्चक्रस्य रहस्याज्ञा मम नाम परायणाः। मम स्तोत्रविधानाय तस्मादाज्ञापयामि वः। कुरुध्वमङ्कितं स्तोत्रं मम नाम सहस्रकैः। येन भक्तैस्तुताया मे सद्यः प्रीतिः परा भवेत्। श्रीहयग्रीव उवाच। इत्याज्ञप्तास्ततो देव्यः श्रीदेव्या ललिताम्बया। रहस्यैर्नामभिर्दिव्यैश्चक्रुस्तोत्रमनुत्तमम्। रहस्यनाम साहस्रम् इति तद्विश्रुतं परम्। ततः कदाचित् सदसि स्थित्वा सिंहासनेऽम्बिका स्वसेवावसरं प्रादात् सर्वेषां कुम्भसम्भवा। सेवार्थमागतास्तत्र ब्रह्माणि ब्रह्मकोटयः। लक्ष्मीनारायणानां च कोटयः समुपागताः। गौरीकोटिसमेतानां रुद्राणामपि कोटयः। मन्त्रिणी दण्डिनी मुख्याः सेवार्थं याः समागताः। शक्तयो विविधाकारास्तासां संख्या न विद्यते। दिव्यौघा मानवौघाश्च सिद्धौघाश्च समागताः। तत्र श्रीललिता देवी सर्वेषां दर्शनं ददौ। तेषु दृष्टोपविष्टेषु स्वे स्वे स्थाने यथाक्रमम्। तत्र श्रीललिता देवी कटाक्षक्षेपचोदिताः। उत्थाय वशिनी मुख्या बद्धाञ्जलिपुटास्तदा। अस्तुवन्नाम साहस्रैः स्वकृतैर्ललिताम्बिकाम्। श्रुत्वास्तवं प्रसन्नाभूल्ललिता परमेश्वरी। ते सर्वे विस्मयं जग्मुर्ये तत्र सदसि स्थिताः। ततः प्रोवाच ललिता सदस्यान् देवतागणान्। ममाज्ञयैव वाग्देव्यश्चक्रुस्तोत्रमनुत्तमम्। अङ्कितं नामभिर्दिव्यैर्मम प्रीतिविधायकैः। तत्पठध्वं सदा यूयं स्तोत्रं मत्प्रीतिवृद्धये। प्रवर्तयध्वं भक्तेषु मम नाम सहस्रकम्। इदं नाम सहस्रं मे यो भक्तः पठते सकृत्। स मे प्रियतमो ज्ञेयः तस्मै कामान् ददाम्यहम्। श्रीचक्रे मां समभ्यर्च्य जप्त्वा पञ्चदशाक्षरीम्। पश्चान्नाम सहस्रं मे कीर्तयेन्मम तुष्टये। मामर्चयतु वा मा वा विद्यां जपतु वा न वा। कीर्तयेन्नाम साहस्रम् इदं मत्प्रीतये सदा। मत्प्रीत्या सकलान् कामान् लभते नात्र संशयः। तस्मान्नाम सहस्रं मे कीर्तयध्वं सदादरात्। श्रीहयग्रीव उवाच। इति श्रीललितेशानी शास्ति देवान् सहानुगान्। तदाज्ञया तदारभ्य ब्रह्मविष्णुमहेश्वराः। शक्तयो मन्त्रिणी मुख्या इदं नाम सहस्रकम्। पठन्ति भक्त्या सततं ललिता परितुष्टये। तस्मादवश्यं भक्तेन कीर्तनीयमिदं मुने। आवश्यकत्वे हेतुस्ते मया प्रोक्तो मुनीश्वरा। इदानीं नाम साहस्रं वक्ष्यामि श्रद्धया शृणु। अस्य श्रीललिता सहस्रनामस्तोत्रमहामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः। अनुष्टुप्छन्दः। श्रीललिता महात्रिपुरसुन्दरी देवता। ऐं बीजं। सौशक्तिः। क्लीं कीलकम्। श्रीललिता महात्रिपुरसुन्दरी प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। सिन्दूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीं मापीनवक्षोरुहाम् पाणिभ्यां मलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीं सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिकाम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीम्। ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसत् हेमपद्मां वराङ्गीम् सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामलिकचुम्बिकस्तूरिकां समन्तहसितेक्षणां शशरचापपाशाङ्कुशाम् अशेषजनमोहिनीमरुणमाल्यभूषाम्बरां जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम्। ॐ ऐं ह्रीं श्रीं ॐ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्भागुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमनिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्गाभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवागचलन्मीनाभलोचना नवचम्बकपुष्पाभनासादण्डविराजिता ताराकान्तितिरस्कारी नासाभरणबासुरा कदम्बमञ्जरी क्लृप्तकर्णपूरमनोहरा ताटङ्गयुगलीभूततपनोटुपमण्डला पद्मरागशिलादर्शपरिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारीरदनच्छदा शुद्धविद्याङ्गुराकारद्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षदिगन्धरा निजसल्लापमाधुर्यविनिर्भत्सितकच्छपी मन्दस्मितप्रभापूरमज्जत्कामेशमानसा अनाकलितसादृश्यचुपुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितगन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपनस्तनी नाभ्यालवालरोमालीलताफलकुचद्वयी लक्ष्यरोमलताधारतासमुन्नेयमध्यमा स्तनभारदलन्मध्यपट्टबन्धबलित्रया अरुणारुणकौसुम्भवस्रभास्वत्कटीतटी रत्नकिङ्गिणिकारम्यरशनादामभूषिता कामेशज्ञातसौभाग्यमार्द्रवोरुद्वयान्विता माणिक्यमकुटाकारजानुद्वयविराजिता इन्द्रगोपपरिक्षिप्तस्मरदूनाभजङ्घिका गूढगुल्पा कूर्मपृष्ठजयिष्णुप्रपदान्विता नखदीधितिसञ्छन्न नमज्जनतमो गुणा पदद्वयप्रभाजालपराकृतसरोरुहा। शिञ्चानमणिमञ्जीरमण्डितश्रीपदाम्बुजाम् मराली मन्दगमना महालावण्यशेवधिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्गस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्कस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घातस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्तशक्तिसेना समन्विता सम्पत्करी समारूढसिन्धूरव्रजसेविता अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता चक्रराजरथारूढ सर्वायुधपरिष्कृता गेयचक्ररथारूढमन्त्रिणी परिसेविता किरिचक्ररथारूढदण्डनाथा पुरस्कृता ज्वालामालिनिका क्षिप्तवह्निप्राकारमध्यगा भण्डसैन्यवधोद्युक्तशक्तिविक्रमहर्षिता नित्या पराक्रमाटोपनिरीक्षणसमुत्सुका भण्डपुत्रवधोद्युक्तबाला विक्रमनन्दिता मन्द्रिण्यम्बा विरचितविषङ्गवधतोषिता विशुक्रप्राणहरणवाराही वीर्यनन्दिता कामेश्वरमुखालोककल्पितश्रीगणेश्वरा महागणेशनिर्भिन्नविघ्नयन्त्रप्रहर्षिता भण्डासुरेन्द्रनिर्मुक्तशस्त्रप्रत्यस्त्रवर्षिणी कराङ्गुलिनखोत्पन्ननारायणदशाकृतिः महापाशुपतास्त्राग्निर्दग्धासुरसैनिका कामेश्वरास्त्रनिर्दग्धसभण्डासुरशून्यका ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवा हरनेत्राग्निसन्धग्धकामसञ्जीवनौषधिः श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा कण्ठाधक्कडिपर्यन्तमध्यकूटस्वरूपिणी शक्तिकूटैकतापन्नकट्यधोभागधारिणी मूलमन्त्रात्मिका मूलकूटत्रयकलेवरा कुलामृतैकरसिका कुलसङ्केतपालिनी कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी अकुला समयान्तस्था समयाचारतत्परा मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मणिपूरान्दरुतिता विष्णुग्रन्थिविभेदिनी आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी तटिल्लता समरुचिः षट्चक्रोपरि संस्थिता महाशक्तिः कुण्डलिनी बिसदन्तुर्तनीयसी भवानी भावनागम्या भवारण्यकुठारिका भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना शादोदरी शान्तिमती निराधारा निरञ्जना निर्लेपा निर्मला नित्या निराकारा निराकुला निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा नीरागा रागमथनी निर्मदा मदनाशिनी निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी निर्ममा ममता हन्त्री निष्पापा पापनाशिनी निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी निस्संशया संशयघ्नी निर्भवा भवनाशिनी निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा निस्तुला नीलचिकुरा निरपाया निरत्यया। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचारशमनी दोषवर्जिता। सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मणी। माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया। महारूपा महापूज्या महापातकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारतिः। महाभोगा मगैश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महाभैरवपूजिता। महेश्वर महाकल्प महाताण्डवसाक्षिणी। महाकामेश महिषी महात्रिपुरसुन्दरी। चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी। महाचतुष्षष्टिकोटि योगिनी गणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। चराचर जगन्नाथा चक्रराचनिकेतना। पार्वती पद्मनयना पद्मरागसमप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा विज्ञानघनरूपिणी। ध्यानध्यातृध्येयरूपा धर्मा धर्मविवर्जिता। विश्वरूपा जागरणी स्वपन्ती तैजसात्मिका। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्रे ब्रह्मरूपा गोप्त्रे गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। सदाशिवानुग्रहता पञ्चकृत्यपरायणा। भानुमण्डलमध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभसगोदरी। उन्मेषनिमिषोत्पन्नविपन्नभुवनावली। सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। आब्रह्मकीटजननी वर्णाश्रमविधायिनी। निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा। श्रुतिसीमन्दसिन्दूरी कृतपादाब्जधूलिका। सकलागमसन्दोगशुक्तिसम्पुटमौक्तिका। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी। अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता। नारायणी नादरूपा नामरूपविवर्जिता। ह्रीङ्कारी ह्रीमती हृद्या हेयोपाधेयवर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणी रस्या रणत्किङ्किनिमेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया। रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा। काम्या कामकलारूपा कदम्बकुसुमप्रिया। कल्याणी जगती कन्दा करुणारससागरा। कलावती कलालापा कान्ता कादम्बरी प्रिया। वरदा वामनयना वारुणी मदविह्वला। विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी। विधात्री वेदजननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी। क्षयविधिर्विनिर्मुक्ता क्षेत्रपालसमर्चिता। विजया विमला वन्द्या वन्दारुजनवत्सला। वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाशविमोचिनी। संहृता शेषपाषण्डा सदाचारप्रवर्तिका। तापत्रयाग्निसन्तप्तसमाह्लादनचन्द्रिका। तरुणी तापसाराध्या तनुमध्या तमोपहा। चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी। स्वात्मानन्दलवीभूतब्रह्माद्यानन्तसन्ततिः। परा प्रत्यक्षितिरूपा पश्यन्ती परदेवता। मध्यमा वैखरी रूपा भक्तमानसहंसिका। कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता। शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता। ओड्यानपीठनिलया बिन्दुमण्डलवासिनी। रहो यागक्रमाराध्या रहस्तर्पणतर्पिता। सत्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता। षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता। नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी। नित्या षोडशिकारूपा श्रीकण्ठार्धशरीरिणी। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी। महाकामेश नयनकुमुदाह्लादकौमुदी। भक्तहार्द्रतमोभेदभानुमद्भानुसन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टेष्ठा शिष्टपूजिता। अप्रमेया स्वप्रकाशा मनोवाचामगोचरा। चिच्छक्तिश्चेदनारूपा जडशक्तिर्जडात्मिका। गायत्री व्याकृतिः सन्ध्या द्विजवृन्दनिषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निस्सीममहिमा नित्ययौवनामदशालिनी। मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः। चन्दनद्रवदिग्धाङ्गी चाम्बेयकुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी। कुलकुण्डालया कौलमार्गतत्परसेविता। कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मदिर्धृतिः। शान्तिः स्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी शुभ्रो शोभना सुरनायिका। कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धिचक्रनिलया रक्तवर्णातिलोचना। खड्वाङ्गादिप्रकरणा वदनैकसमन्विता। पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी। अमृतादिमहाशक्तिसंवृदा डागिनीश्वरी। अनाहताब्जनिलया श्यामा भावदनद्वया। दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता। कालरात्र्यादिशक्त्यौघवृता स्निग्धौधनप्रिया। महावीरेन्द्रवरदा रागिण्यम्बा स्वरूपिणी। मणिपूराब्जनिलया वदनत्रयसंयुता। वज्रादिकायुधोपेता डामर्यादिभिरावृता। रक्तवर्णा मांसनिष्ठा कुडान्नप्रीतमानसा। समस्तभक्तसुखदा लागिन्यम्बा स्वरूपिणी। स्वाधिष्ठानाम्बुजगदा चतुर्वक्त्रमनोहरा। शूलाद्यायुधसम्पन्ना पीतवर्णादिगर्विता। मेदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता। दध्यन्नासक्तहृदया काकिनी रूपधारिणी। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थि संस्थिता। अङ्कुशादिप्रहरणा वरदादिनिषेविता। मुद्गौदनासक्तचित्ता सागिन्यम्बा स्वरूपिणी। आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता। हरिद्रान्नैकरसिका हाकिनी रूपधारिणी। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता। सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। सर्वोदनप्रीतचित्ता यागिन्यम्बा स्वरूपिणी। स्वाहा स्वधामदिर्मेधा श्रुतिस्मृतिरनुत्तमा। पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना। पुलोमजार्चिता बन्धमोचनी बर्भरहलका। विमर्शरूपिणी विद्या वियदादिजगत्प्रसूः। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी। कात्यायनी कालहन्त्री कमलाक्षनिषेविता। ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा। मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी। मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी। पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी। माध्वीपानालसा मत्ता मातृकावर्णरूपिणी। महाकैलासनिलया मृणालमृदुदोर्लता। महनीया दयामूर्तिर्महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता। श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्षकिङ्करी भूतकमला कोटिसेविता। शिरस्थिता चन्द्रनिभा भालस्तेन्द्रधनुः प्रभा। हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका। दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी। गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः। देवेशी दण्डनीतिस्था दहराकाशरूपिणी। प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता। कलात्मिका कलानाथा काव्यालापविनोदिनी। सचामररमावाणी सव्यदक्षिणसेविता। आदिशक्तिरमेयात्मा परमा पावना कृतिः। अनेककोटिब्रह्माण्डजननी दिव्यविग्रहा। क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता। उमाशैलेन्द्रतनया गौरी गन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी। ध्यानगम्या परिच्छेद्या ज्ञानता ज्ञानविग्रहा। सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी। लोपामुद्रार्चिता लीला क्लृप्तब्रह्माण्डमण्डला। अदृश्या दृश्यरहिता विज्ञात्री वेद्यवर्जिता। योगिनी योगदा योग्या योगानन्दा युगन्धरा। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिस्वरूपिणी। सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी। एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता। अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी। बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया। भाषारूपा बृहत्सेना भावा भावविवर्जिता। सुखाराध्या शुभकरी शोभना सुलभा गतिः। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा। राजत्कृपा राजपीठनिवेशितनिजाश्रिता। राज्यलक्ष्मी कोशनाथा चतुरङ्गबलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागरमेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधिर्विनिर्मुक्ता सदा शिवपतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी। सनकातिसमाराध्या शिवज्ञानप्रदायिनी। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी। नामपारायणप्रीता नन्दिविद्यानटेश्वरी। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। लास्यप्रियालयकरी लज्जारम्भादिवन्दिता। भवदा वसुधा वृष्टिः पापारण्यदवानला। दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा। भाग्याब्धिचन्द्रिका भक्तचित्तकेकिघना घना। रोगपर्वतदम्बोलिर्मृत्युतारुकुठारिका। महेश्वरी महाकाली महाग्रासा महाशना। अपर्णा चण्डिका चण्डमुण्डा सुरणिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी। त्रिवर्गदात्री सुभगा त्र्यम्बका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुराधर्षा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दारकुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखी। प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्डभैरवाराध्या मन्त्रिणी न्यस्तराज्यधूः। त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परः परा। सत्यज्ञानानन्दरूपा सामरस्य परायणा। कपर्दिनी कलामाला कामधुक्कामरूपिणी। कलानिधिः काव्यकला रसज्ञा रसशेवधिः। पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परञ्ज्योतिः परन्धाम परमानुः परात्परा। पाशगस्ता पाशगन्त्री परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिणी सती। ब्रह्माणी ब्रह्मजननी बहुरूपा बुधार्चिता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी। विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावज्ञा भवरोगघ्नी भवच्चक्रप्रवर्तिनी। छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी। उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी। जन्ममृत्युजरा तप्तजनविश्रान्तिदायिनी। सर्वोपनिषदुद्घुष्टा शान्त्यतीतकलात्मिका। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा। कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा। कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता। कनत्कनकताडङ्गा लीला विग्रहधारिणी। अजाक्षयविनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी। अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा। त्रयी त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी। निरामाया निरालम्बा स्वात्मा रामा सुधासृतिः। संसारपङ्कनिर्मग्नसमुद्धरणपण्डिता। यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। धर्माधारा धनाध्यक्षा धनधान्यविवर्धिनी। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयोनिर्योनिनिलया कूटस्था कुलरूपिणी। वीरगोष्ठी प्रिया वीरा नैष्कर्म्यानादरूपिणी। विज्ञानकलना कल्या विदग्धा बैन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी। सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी। सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी। स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता। चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया। सदोदिता सदा तुष्टा तरुणादित्यपाटला। दक्षिणा दक्षिणाराध्या तरस्मेरमुखाम्बुजा। कौलिनी केवलानर्घ्या कैवल्यपददायिनी। स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा। मनस्विनी मानवती महेशी मङ्गलाकृतिः। विश्वमाता जगद्धात्री विशालाक्षी विरागिनी। प्रगल्भा परमोदारा परामोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। पञ्चयज्ञप्रिया पञ्चप्रेतपञ्चाधिशायिनी। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी। शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धराधरसुता धन्या धर्मिणी धर्मवर्धिनी। लोकातीता गुणातीता सर्वातीता शमात्मिका। बन्धूककुसुमप्रख्या बाला लीला विनोदिनी। सुमङ्गली सुखकरी सुवेषाढ्या सुवासिनी। सुवासिन्यर्चनप्रीता शोभना शुद्धमानसा। बिन्दुतर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी। ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। योनिमुद्रा त्रिकण्ठेशी त्रिगुणाम्बा त्रिगोनगा। अनघाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी। अभ्यासादिशयज्ञाता षडध्वातीतरूपिणी। अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका। आबालगोपविदिता सर्वानुल्लङ्घ्य शासना। श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललितादेव्या नाम्नां साहस्रकं जगुः। इत्येवं नाम साहस्रं कथितं ते घटोद्भवा। रहस्यानां रहस्यं च ललिता प्रीतिदायकम्। अनेन सदृशं स्तोत्रं न भूतं न भविष्यति। सर्वरोगप्रशमनं सर्वसम्पत्प्रवर्धनं। सर्वापमृत्युशमनं कालमृत्युनिवारणम्। सर्वज्वरार्तिशमनं दीर्घायुष्यप्रदायकम्। पुत्रप्रदम् अपुत्राणां पुरुषार्थप्रदायकम्। इदं विशेषात् श्रीदेव्या स्तोत्रं प्रीतिविधायकम्। जपेन्नित्यं प्रयत्नेन ललितोपास्ति तत्परः। प्रातस्नात्वा विधानेन सन्ध्याकर्म समाप्य च। पूजागृहं ततो गत्वा चक्रराजं समर्चयेत्। विद्यां जपेत् सहस्रं वा 300 शतमेव वा। रहस्यनाम साहस्रम् इदं पश्चात् पठेन्नरः। जन्ममध्ये सगृच्चापि ययेतत् पठते सुधीः। तस्य पुण्यफलं वक्ष्ये शृणु त्वं कुम्भसम्भवा। गङ्गादिसर्वतीर्थेषु यस्नायात् कोटिजन्मसु। कोटिलिङ्गप्रतिष्ठां च यः कुर्यात् विमुक्तके। कुरुक्षेत्रे तु यो दद्यात् कोटिवारं रविग्रहे। कोटिं सौवर्णभाराणां श्रोत्रियेषु द्विजन्मसु। यः कोटिं हयमेधानामागरेत् गाङ्गरोधसी। आचरेत् कूपकोटीर्यो निर्जले मरुभूतले। दुर्भिक्षे यः प्रतिदिनं कोटिब्राह्मणभोजनम्। श्रद्धया परया कुर्यात् सहस्रपरिवत्सरान्। तत्पुण्यं कोटिगुणितं लभेत् पुण्यमनुत्तमम्। रहस्यनाम साहस्रे नाम्नोऽप्येकस्य कीर्तनात्। रहस्यनाम साहस्रे नामैकमपि यः पठेत्। तस्य पापानि नश्यन्ति महान्त्यपि न संशयः। नित्यकर्म अननुष्ठानात् निषिद्धकरणादपि। यत्पापं जायते पुंसां तत्सर्वं नश्यति ध्रुवम्। बहुनात्र किमुक्तेन शृणु त्वं कुम्भसम्भवा। अत्रैकनाम्नो या शक्तिः पातकानां निवर्तने। तन्निवर्त्यमघं कर्तुं नालं लोकाश्चतुर्दश। यस्त्यक्त्वा नाम साहस्रं पापहानिमभीप्सति। स हि शीतनिवृत्त्यर्थं हिमशैलं निषेवते। भक्तो यः कीर्तयेन्नित्यम् इदं नाम सहस्रकम्। तस्मै श्रीललिता देवी प्रीताभीष्टं प्रयच्छति। अकीर्तयन्निदं स्तोत्रं कथं भक्तो भविष्यति। नित्यं सङ्कीर्तनाशक्तः कीर्तयेत् पुण्यवासरे। सङ्क्रान्तौ विषुवे चैव स्वजन्मत्रितये यने। नवम्यां वा चतुर्दश्यां सितायां शुक्रवासरे। कीर्तयेन्नाम साहस्रं पौर्णमास्यां विशेषतः। पौर्णमास्यां चन्द्रबिम्बे ध्यात्वा श्रीललिताम्बिकां। पञ्चोपचारैः सम्पूज्य पठेन्नाम सहस्रकम्। सर्वे रोगाः प्रणश्यन्ति दीर्घायुष्यं च विन्दति। अयमायुष्करो नाम प्रयोगः कल्पचोदितः। ज्वरार्तं शिरसि स्पृष्ट्वा पठेन्नाम सहस्रकम्। तत्क्षणात् प्रशमं याति शिरस्तोदो ज्वरोऽपि च। सर्वव्याधिनिवृत्त्यर्थं स्पृष्ट्वा भस्म जपेदिदम्। तद्भस्मधारणादेव नश्यन्ति व्याधयः क्षणात्। जलं सम्मन्त्र्य कुम्भस्थं नाम साहस्रतो मुने। अभिषिञ्चेद्ग्रहग्रस्तान् ग्रहा नश्यन्ति तत्क्षणात्। सुधासागरमध्यस्तां ध्यात्वा श्रीललिताम्बिकां यः पठेन्नाम साहस्रं विषं तस्य विनश्यति। वन्ध्यानां पुत्रलाभाय नाम साहस्रमन्त्रितम्। नवनीतं प्रताद्यात्तु पुत्रलाभो भवेद्ध्रुवम्। देव्याः पाशेन सम्बद्धामाकृष्टामङ्कुशेन च ध्यात्वाभीष्टां स्त्रियं रात्रौ जपेन्नाम सहस्रकम्। आयाति स्वसमीपं सा यद्यप्यन्तःपुरं गता। राजाकर्षणकामश्चेद्राजा वसतधिङ्मुखः। त्रिरात्रं यः पठेदेतत् श्रीदेवी ध्यानतत्परः स राजा पारवश्येन तुरङ्गं वामतङ्गजम्। आरुह्यायाति निकटं दासवत्प्रणिपत्य च तस्मै राज्यं च कोशं च ददात्येव वशं गतः। रगस्य नाम साहस्रं यः कीर्तयति नित्यशः तन्मुखालोकमात्रेण मुह्येद्लोकत्रयं मुने। यस्त्विदं नाम साहस्रं सकृत्पठति भक्तिमान् तस्य ये शत्रवस्तेषां निहन्ता शरभेश्वरः। यो वाभिचारं कुरुते नाम साहस्रपाठके निवर्त्य तत्क्रियां हन्यात्तं वै प्रत्यङ्गिरा स्वयं। ये क्रूरदृष्ट्या वीक्षन्ते नाम साहस्रपाठकं तानन्धान् कुरुते क्षिप्रं स्वयं मार्ताण्डभैरवः। धनं यो हरते चौरैः नाम साहस्रजापिनः यत्र कुत्र स्थितं वापि क्षेत्रपालो निहन्ति तं। विद्यासु कुरुते वादं यो विद्वान् नाम जापिना तस्य वाक्स्तम्भनं सद्यः करोति न कुलेश्वरी। यो राजा कुरुते वैरं नाम साहस्रजापिना चतुरङ्गबलं तस्य दण्डिनी संहरेत् स्वयं। यः पठेन्नाम साहस्रं षण्मासं भक्तिसंयुतः लक्ष्मीश्चाञ्चल्यरहिता सदा तिष्ठति तद्गृहे। मासमेकं प्रतिदिनं त्रिवारं यः पठेन्नरः भारती तस्य जिह्वाग्रे रङ्गे नृत्यति नित्यशः। यस्त्वेकवारं पठति पक्षमात्रमतन्द्रितः मुह्यन्ति कामवशगा मृगाक्षस्तस्य वीक्षणात्। यः पठेन्नाम साहस्रं जन्ममध्ये सकृन्नरः तद्दृष्टिर्गोचराः सर्वे मुच्यन्ते सर्वगिल्बिषैः। यो वेत्ति नाम साहस्रं तस्मै देयं द्विजन्मने अन्नं वस्त्रं धनं धान्यं नान्येभ्यस्तु कदाचन। श्रीमन्त्रराजं यो वेत्ति श्रीचक्रं यः समर्चति यः कीर्तयति नामानि तं सत्पुत्रं विदुर्बुधाः। तस्मै देयं प्रयत्नेन श्रीदेवी प्रीतिमिच्छता न कीर्तयति नामानि मन्त्रराजं न वेत्ति यः। पशुतुल्यस्य विज्ञेयस्तस्मै दत्तं निरर्थकम्। परीक्ष्य विद्या विदुषस्तेभ्यो दद्याद्विचक्षणः। श्रीमन्त्रराजसदृशो यथा मन्त्रो न विद्यते देवता ललिता तुल्या यथा नास्ति घटोद्भवा। रगस्य नाम साहस्रतुल्या नास्ति तथा स्तुतिः। लिखित्वा पुस्तके यस्तु नाम साहस्रमुत्तमम् समर्चयेत् सदा भक्त्या तस्य तुष्यति सुन्दरी। बहुनात्र किमुक्तेन शृणुत्वं कुम्भसम्भवाम्। नानेन सदृशं स्तोत्र सर्वतन्त्रेषु दृश्यते तस्मादुपासको नित्यं कीर्तयेदिममादरात्। येभिर्नाम सहस्रैस्तु श्रीचक्रं योर्चयेत् सकृत् पद्मैर्वा तुलसीपुष्पैः कल्हारैर्वा कदम्बकैः चम्बकैर्जातिकुसुमैर्मल्लिकाकरवीरकैः उत्पलैर्बिल्वपत्रैर्वा कुन्तकेसरपाटलैः अन्यैः सुगन्धिकुसुमैः केतकी माधवीमुखैः तस्य पुण्यफलं वक्तुं न शक्नोति महेश्वरः। सा वेत्ति ललिता देवी स्वचक्रार्चनजं फलम् अन्ये कथं विजानीयुः ब्रह्माद्याः स्वल्पमेधसः। प्रतिमासं पौर्णमास्यां येभिर्नाम सहस्रकैः रात्रौ यश्चक्रराजस्थामर्चयेत् परदेवतां स एव ललितारूपस्तद्रूपा ललिता स्वयं। न तयोर्विद्यते भेतो भेतकृत् पापकृद् भवेत्। महानवम्यां यो भक्तः श्रीदेवीं चक्रमध्यगाम् अर्चयेन्नाम साहस्रैस्तस्य मुक्तिः करे स्थिता। यस्तु नाम सहस्रेण शुक्रवारे समर्चयेत् चक्रराजे महादेवीं तस्य पुण्यफलं शृणु। सर्वान् कामानवाप्येग सर्वसौभाग्यसंयुतः पुत्रपौत्रादिसंयुक्तो भुक्त्वा भोगान्यथेप्सितान्। अन्ते श्रीललितादेव्याः सायुज्यम् अतिदुर्लभम्। प्रार्थनीयं शिवाद्यैश्च प्राप्नोत्येव न संशयः। यः सहस्रं ब्राह्मणानां येभिर्नाम सहस्रकैः समर्च्य भोजयेद्भक्त्या पायसापूपषड्रसैः तस्मै प्रीणाति ललिता सुसाम्राज्यं प्रयच्छति। न तस्य दुर्लभं वस्तु त्रिषु लोकेषु विद्यते। निष्कामः कीर्तयेद्यस्तु नाम साहस्रमुत्तमम्। ब्रह्मज्ञानमवाप्नोति येन मुच्येत बन्धनात्। धनार्थी धनमाप्नोति यशोऽर्थी चापुण्याद्यशः। विद्यार्थी चापुण्याद्विद्यां नाम साहस्रकीर्तनात्। नानेन सदृशं स्तोत्रं भोगमोक्षप्रदं मुने। कीर्तनीयमिदं तस्माद्भोगमोक्षार्थिभिर्नरैः चतुराश्रमनिष्ठैश्च कीर्तनीयमिदं सदा। स्वधर्मसमनुष्ठानवैकल्यपरिपूर्तये कलौ पापैकबहुले धर्मानुष्ठानवर्जिते। नामसङ्कीर्तनं मुक्त्वा नृणां नान्यत्परायणम्। लौकिकाद्वचनं मुख्यं विष्णुनामानुकीर्तनम्। विष्णुनामसहस्राच्च शिवनामैकमुत्तमम्। शिवनामसहस्राच्च देव्यानामैकमुत्तमम्। देवीनामसहस्राणि कोटिशः सन्ति कुम्भजा। तेषु मुख्यं दशविधं नाम साहस्रमुच्यते। गङ्गा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश। रगस्य नाम साहस्रम् इदं शस्तं दशस्वपि। तस्मात् सङ्कीर्तयेन्नित्यं कलिदोषनिवृत्तये। मुख्यं श्रीमातृनामेति न जानन्ति विमोहिताः। विष्णुनामपराः केचित् शिवनामपराः परे। न कश्चिदपि लोकेषु ललिता नाम तत्परः। येनान्यदेवता नाम कीर्तितं जन्मकोटिषु। तस्यैव भवति श्रद्धा श्रीदेवी नाम कीर्तने। चरमे जन्मनि यथा श्रीविद्योपासको भवेत्। नामसाहस्रपाठश्च तथा चरमजन्मनि। यथैव विरला लोके श्रीविद्या राजवेदिनः तथैव विरला गुह्यनामसाहस्रपाठकाः। मन्त्रराजजपश्चैव चक्रराजार्चनं तथा रगस्य नाम पाठश्च नाल्पस्य तपसः फलम्। अपठन्नाम साहस्रं प्रीणयेद्यो महेश्वरीं। सचक्षुषा विना रूपं पश्येदेव विमूढधीः। रगस्य नाम साहस्रं त्यक्त्वा यः सिद्धिकामुकः सभोजनं विना नूनं क्षुन्निवृत्तिमभीप्सति। यो भक्तो ललिता देव्या स नित्यं कीर्तयेदिदं। नान्यथा प्रीयते देवी कल्पकोटिशतैरपि। तस्माद्रहस्य नामानि श्रीमातुः प्रयतः पठेत्। इति ते कथितं स्तोत्रं रहस्यं कुम्भसम्भवा। नाविद्या वेदिने ब्रूयान्ना भक्ताय कदाचन। यथैव गोप्या श्रीविद्या तथा गोप्यमिदं मुने। पशुतुल्येषु न ब्रूयाज्जनेषु स्तोत्रमुत्तमम्। यो ददाति विमूढात्मा श्रीविद्यारहिताय च तस्मै कुप्यन्ति योगिन्यः सोऽनर्थः सुमहान् स्मृतः। रहस्य नाम साहस्रं तस्मात् सङ्गोपयेदितम्। स्वतन्त्रेण मया नोक्तं तवापि कलशोद्भव। ललिता प्रेरणेनैव मयोक्तं स्तोत्रमुत्तमम्। कीर्तनीयमिदं भक्त्या कुम्भयोने निरन्तरम्। तेन तुष्टा महादेवी तवाभीष्टं प्रदास्यति। श्रीसूत उवाच। इत्युक्त्वा श्रीहयग्रीवो ध्यात्वा श्रीललिताम्बिकाम् आनन्दमग्नहृदयः सद्यः पुलकितोऽभवत्। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्यसंवादे श्रीललितासहस्रनामस्तोत्रं सम्पूर्णम्।